कौण्डिन्यगोत्रोद्भवस्य शिवानामधेयस्य किरण्नामधेयस्य सकुटुम्बानां सबान्धवानां सकलक्षेमस्थैर्य धैर्यवीर्य विजया भय आयुरारोग्यैश्वर्य परमेश्वर परमेश्वरी श्रीमन्महश्री महा गायत्री देवी देवताः दिव्य अनुग्रह संपूर्ण करुण कटाक्षेण वीक्षण फल सिद्ध्यर्थं विद्या उद्योग व्यापार व्यवसाय सकल सर्वरंगेण अत्यंतानुकूल्यता फल सिद्ध्यर्थं प्रवर्धमान सिद्ध्यर्थं। बिये नमः परमात्मिकाय नमः वाच्ये नमः पद्मालयाय नमः पद्मगन्धिन्ये नमः पुण्यगन्धाय नमः सुप्रसन्नाय नमः प्रसादाभिमुख्ये नमः अनीश्वर्ये नमः जगदीश्वर्ये नमः महेश्वर्ये नमो नमः वेदशक्त्ये नमः आदिशक्तिपराशक्तिः। मघोरेभ्यो नमस्कारः। घोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यः नमस्ते अष्टरुद्रवेभ्यः। ओम भूर्भुवस्सुवः तत्सवितुर्वरेण्यं धीमहि धियो यो नः प्रचोदयात्। श्रीमन्महा श्रीमाता गायत्री देवी देवताभ्यो नमो नमः। हर हर महादेव्यै शंभो शंकर महादेव्यै महाशक्त्यै महाकाली स्वरूपिण्यै नमो नमः। नीराजनां संदर्शयामि। నా పేరు శివ, మాది వంకమామిడి. ఇక్కడ ఆశ్రమం ఉందని మా ఫ్రెండ్స్ త్రూ తెలుసుకున్నాము. ఇక్కడ 100 kgs rice bag donate చేయడం జరిగింది ఈరోజు. ఇక్కడ ఆశ్రమం అంతా చాలా బాగుంది, నీట్గా ఏరియా. లేడీస్కి ఫ్లోట్స్ అయినా టెంపుల్స్ ఇక్కడ విజిటింగ్ వీళ్ళు తీసుకునే విధానమైనా చాలా బాగుంది. ఈరోజు చాలా మంచిగా అనిపించింది మాకు ఇక్కడ రావడం.